पितृदेवनॄणाम् अहोरात्र व्यवस्था इति विषयोपरि अद्य अध्ययनं कुर्मः। अस्माकम् अध्ययनस्य प्रारम्भे एकं मङ्गलाचरणं वयं पश्यामः। मङ्गलाचरणे सन्दर्शनं वितनुते पितृदेवनॄणां माशाब्दवाशरदलैरथ ऊर्ध्वगं यत् सव्यं क्वचित् क्वचिदुपेत्यपशव्यमेकम् ज्योतिः परं दिशतु वस्त्वमितां श्रियं नः। ज्योतिः परं ज्योतिः सूर्यः अस्माकं कृते अमितां श्रियं दिशतु प्रयच्छतु इति मङ्गलाचरणस्य प्रमुखलक्ष्यं वर्तते। परन्तु अस्मिन् श्लोके सिद्धान्तस्य के विषयाः मङ्गलाचरणे मन्त्रेश्वरेण फलदीपिका ग्रन्थे सिद्धांत ज्योतिषस्य तत्र विषयाः प्रकाशिताः। यथा संदर्शनं वितनुते पितृदेवनॄणां माशाब्दवाशरदलैरथ ऊर्ध्वगं यत्। यदा सूर्यः ऊर्ध्वगम् इत्युक्ते क्षितिज ऊर्ध्वस्थे रवौ दिनम्, अर्थात् अस्माकं क्षितिजस्य उपरि भागे यदा सूर्यः आगच्छति, क्षितिजस्य उपरि भागे, अत्र क्षितिजं नाम अस्माकं पृथिवी अनन्तरम् आकाशः, यत्र यत्र चतुर्पार्श्वे संपातं वृत्ताकार रूपं दृश्यते। जब हम लोग समुद्र के किनारे खड़े हो जाते हैं, हमारा जो समुद्र के दूसरे पारी हम लोगों को दिखाई नहीं देता है। क्या दिखाई देता है ना, समुद्र पृथ्वी के साथ सटा हुआ हम लोगों को दिखाई देता है, वह भी एक वृत्ताकार के रूप में। अर्थात तत्र क्षितिजं नाम आकाश पृथिवी अनयोः संपात रूपं वृत्ताकार रूपमेव अस्माकं क्षितिजम्। अन्य एकं क्षितिजस्य परिभाषा अस्माकम् उपरि अस्माकम् आकाशम् इत्युक्ते खमध्यं वर्तते। भूकेन्द्रात् स्वदेशस्पृक् नभगतं सूत्रं नभे यत्र लगति तदेव खमध्यम्। खमध्यात् 90 व्यासार्धेन कृतं वृत्तं क्षितिजवृत्तम्। अस्माकं क्षितिजे यदा सूर्यः प्राक्क्षितिजे आगच्छति तदानीमेव सूर्योदयः अस्माभिः दृश्यते, प्रतिदिनमेव दृश्यते। क्षितिज संपाते सूर्ये सन्निधिगे सूर्ये सूर्यस्य उदयः। सूर्योदयात् सूर्य अस्तं यावत्, अर्थात यदा सूर्यः अस्माकम् अस्तक्षितिजे आगच्छति तत्पर्यन्तमेव दिनस्य प्रवृत्तिः सूर्योदयात् सूर्य अस्तं यावत्। अर्थात क्षितिज ऊर्ध्वस्थे और ऊर्ध्वभागे रवौ सूर्ये सति दिनं भवति। संदर्शनं वितनुते पितॄणां देवानां नृणाम् एव अहोरात्रम् इत्युक्ते दिनं। दिवसस्य अत्र उच्यते मासस्य दलम्, अब्दस्य दलं, वासरस्य दलं। पितॄणां मासस्य अर्धम्, अर्थात चांद्रमासस्य यत् अर्धं, संपूर्ण चांद्रमासः इत्युक्ते अमान्तात् अमान्तं यावत् चांद्रमासः। चांद्रमासस्य अर्धमेव पितॄणां किं भवति न दिनं। तथैव देवानां न वर्षस्य सौरवर्षस्य यत् अर्धं षड्मासात्मकम् एव देवानां दिनं। वासरस्य अर्धं नृणाम् एव दिनम् इति पितृदेवनॄणामेव अर्धमेव दिनं भवति। क्वचित् सव्यं क्वचित् अपशव्यं। सव्यं नाम उत्तरायणम्, अपशव्यं नाम दक्षिणायनं। वयं सर्वदा जानीमः यदा सूर्यः कुत्र आगच्छति न मिथुनान्ते कर्कादौ दक्षिणायनस्य प्रवृत्तिः, तथैव यदा मकरादौ धन्वन्ते आगच्छति तदा उत्तरायणस्य प्रवृत्तिः। सायनसूर्य 22 जून एवं तत्र 22 जून मध्ये आगच्छति कुत्र न मकरादिबिन्दु, एवं 23 डिसेम्बर मध्ये आगच्छति कदा कुत्र न मकरादिबिन्दु। कर्कादिबिन्दु 22 जून, मकरादिबिन्दु तत्र 23 डिसेम्बर। उत्तरायणस्य आरम्भः, दक्षिणायनस्य आरम्भः। यदा उत्तरायणं क्वचित् सव्यं क्वचित् अपशव्यं यथा यथा चलनं तथैव दिवसस्य वृद्धिः रात्रेः क्षयश्च भवति।
अर्थात तत्र अहोरात्रस्य व्यवस्था सूर्यस्य उत्तरायणचलनं दक्षिणायनचलनम् एवं मेषादिबिन्दौ उत्तरगोलस्य आरम्भः तुलादिबिन्दौ दक्षिणगोलस्य आरम्भः तदनुसारेण एव अहोरात्रस्य व्यवस्था परिकल्प्यते। एवं तत्र भास्कराचार्येण उच्यते दिनं दिनेशस्य यतः अत्र दर्शने तमी तमोहं तु रदर्शने सति इति भास्कराचार्यस्य वचनं। यदा संवत्सर विषये वा दिव्यदिनं वा देवासुराणाम् अहोरात्र व्यवस्थायां विषये सूर्य सिद्धान्ते उच्यते अइन्दवस्तिथिभिः तद्वत् संक्रांत्या सौर उच्यते मासेर्द्वासिभिः वर्षं दिव्यं तदह उच्यते। अइन्दवः तिथिभिः, तिथिभिः इत्युक्ते तिथि 30 तिथयः भवन्ति एकस्मिन् चान्द्रमासे। चान्द्रमासः नाम अमान्तात् अमान्तं यावत् चान्द्रमासः। दर्शान्ते सूर्यचन्द्रयोः संगमः अन्तर अभावः भवति तस्मिन् काले, ततः एव चान्द्रमासः। चान्द्रमासे एव पितॄणाम् अहोरात्रं। सौरमास संक्रान्तितः संक्रान्तिं यावत् सौरमासः। 12 सौरमासैः एकं वर्षं भवति, तद्भवति सौरवर्षं। तदेव देवासुराणाम् अहोरात्रम्। अहोरात्रं कथं भवति इत्युक्ते देवासुराणां देवाः कुत्र निवसन्ति इत्युक्ते उत्तरमेरौ देवाः दक्षिणमेरौ राक्षसाः निवसन्ति। तत्र यदा तेषाम् एव देवासुराणां क्षितिजं भवति विषुवत् रेखा। अतः विषुवत् रेखायां यदा सूर्यः आगच्छति, विषुवत् रेखायां कदा आगच्छति न गोलसन्धौ नाडीक्रान्तिवृत्तयोः सम्पातबिन्दौ इत्युक्ते मेषादिबिन्दौ यदा सूर्यः आगच्छति तदानीम् 21 मार्च दिनाङ्के सूर्यः विषुवत् रेखायाम् आगच्छति। तेषां देवानां दिवसस्य आरम्भः भवति। दिवसस्य अन्तः देवानां कदा न तत्र तुलादौ इत्युक्ते 23 सितम्बर् दिनाङ्के सायं सूर्यः यदा तुलादौ आगच्छति तस्मिन् एव पुनः गच्छति। इतः विषुवत् रेखातः सार्ध तत्र 23 डिग्री 30 कला तक परम क्रांति तक 23.5 डिग्री तक परम क्रांति होती है। तो परम क्रांति तक जाने के लिए 3 महीना, फिर से लौटने के लिए 3 महीना, ये तुलादी में आके पहुंच जाता है। फिर से शून्य क्रांति का ये दिन होता है, ये हो जाता है परम क्रांति का दिन। इसको हम लोग परम क्रांति का दिन कहते हैं। 22 जून को लौटने के लिए भी 3 महीना लगता है। फिर से 23 सितंबर को आ जाता है सूर्य इसी बिंदु में। तो 3 महीना जाने के लिए, 3 महीना आने के लिए 6 महीना तक वो उत्तर गोल में रहते हैं, क्योंकि यह जो विषुवत रेखा 2 भाग में बांट देता है। यहाँ देवता निवास करते हैं। देवता निवास करने के लिए कारण इनका क्या हो जाता है, यह अहोरात्र हो जाता है, दिन हो जाता है। तो 21 मार्च से लेके 23 सितंबर तक देवताओं का दिन। यदा देवतानां दिनं तदा राक्षसानां रात्रिः, यदा राक्षसानां दिनं तदा देवानाम् एव रात्रि, विपरीतक्रमेण भवति। अतः अस्मिन् सन्दर्भे श्लोके अत्र उच्यते सुरासुराणां, तत्र सूर्यसिद्धान्ते एव उच्यते सुरासुराणाम् अन्योन्यम् अहोरात्रं विपर्ययात्। एतेषां सुरासुराणाम् अहोरात्रं विपरीतक्रमेण भवति एव। तथैव तत्र चान्द्रमास प्रसंगे समयः अल्पः, अतः संक्षेपेण एव समाप्तिं करोमि। तत्र चान्द्रमास प्रसंगे तिथिभिः चान्द्रमासः पित्रम् अहं स्मृतं निशाच मास पक्षान्तो तयोर्मध्ये विभागतः दर्शान्ते पितॄणाम् एव दिवसस्य किम् अर्धम् इत्युक्ते दिनार्धम भवति दर्शान्ते। दर्शान्त नाम अमान्ते, अमावस्या के अंतिम काल में क्या होता है, विदुर्ध्वभागे पितरः वसन्ति इति नियमेन। विदु के चंद्रमा के ऊर्ध्वभाग में पितृलोक रहते हैं। इसीलिए हमको जब चंद्रमा दर्शन नहीं होता है तब उसका शुक्ल भाग, चंद्र से शुक्ल भाग पितॄणां कृते दृश्यते। अतः तेषां पितॄणां दिनस्य अर्धं कदा भवति न दर्शान्ते, दिनस्य रात्र्यर्धं कदा भवति न पूर्णिमान्ते रात्र्यर्धकालो भवति। एतावत् कृष्णपक्षस्य सप्तम्यार्धकाले
तेषां पितॄणां दिवसस्य आरम्भः एवं शुक्लपक्षस्य सार्धसप्तम्यां दिनान्तं भवति दिनान्ते निशारम्भः। विपरीतक्रमेण यदा शुक्लपक्ष सार्धसप्तमीतः कृष्णपक्षस्य सार्धसप्तमीं यावत् रात्रिः, कृष्णपक्षस्य सार्धसप्तमीतः शुक्लपक्षस्य सार्धसप्तमीं यावत् दिवसं भवति केषां न पितॄणाम्। एवं देवानां मनुष्याणाम् एवं तत्र पितॄणाम् अहोरात्र व्यवस्था इति विचार्यते। इतोपि विषयाः सन्ति, अग्रिमकक्षायां वयं पठामः। धन्यवादः समयेषां कृते।